ॐ आनाले आनाले विषादे विषादे वीरवज्रधारे बन्धबन्धानि वज्रपाणिफट् हुं धुरुं फस्वाहा ॐ आनाले आनाले विषादे विषादे वीरवज्रधारे बन्धबन्धानि वज्रपाणिफट् हुं धुरुं फस्वाहा ॐ आनाले आनाले विषादे विषादे वीरवज्रधारे बन्धबन्धानि वज्रपाणिफट् हुं धुरुं फस्वाहा ॐ आनाले आनाले विषादे विषादे वीरवज्रधारे बन्धबन्धानि वज्रपाणिफट् हुं धुरुं फस्वाहा ॐ आनाले आनाले विषादे विषादे वीरवज्रधारे बन्धबन्धानि वज्रपाणिफट् हुं धुरुं फस्वाहा ॐ आनाले आनाले विषादे विषादे वीरवज्रधारे बन्धबन्धानि वज्रपाणिफट् हुं धुरुं फस्वाहा ॐ आनाले आनाले विषादे विषादे वीरवज्रधारे बन्धबन्धानि वज्रपाणिफट् हुं धुरुं फस्वाहा ॐ आनाले आनाले विषादे विषादे वीरवज्रधारे बन्धबन्धानि वज्रपाणिफट् हुं धुरुं फस्वाहा ॐ आनाले आनाले विषादे विषादे वीरवज्रधारे बन्धबन्धानि वज्रपाणिफट् हुं धुरुं फस्वाहा ॐ आनाले आनाले विषादे विषादे वीरवज्रधारे बन्धबन्धानि वज्रपाणिफट् हुं धुरुं फस्वाहा ॐ आनाले आनाले विषादे विषादे वीरवज्रधारे बन्धबन्धानि वज्रपाणिफट् हुं धुरुं फस्वाहा ॐ आनाले आनाले विषादे विषादे वीरवज्रधारे बन्धबन्धानि वज्रपाणिफट् हुं धुरुं फस्वाहा ॐ आनाले आनाले विषादे विषादे वीरवज्रधारे बन्धबन्धानि वज्रपाणिफट् हुं धुरुं फस्वाहा ॐ आनाले आनाले विषादे विषादे वीरवज्रधारे बन्धबन्धानि वज्रपाणिफट् हुं धुरुं फस्वाहा ॐ आनाले आनाले विषादे विषादे वीरवज्रधारे बन्धबन्धानि वज्रपाणिफट् हुं धुरुं फस्वाहा